महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। नमस्कार, माझे नाव गार्गी संजय बाकळकर, राहणार राजापूर रत्नागिरी, वय 11 वर्षी। ओम नमस्ते गणपतये, त्वमेव प्रत्यक्षं तत्त्वमसि, त्वमेव केवलं कर्तासि, त्वमेव केवलं धर्तासि, त्वमेव केवलं हर्तासि, त्वमेव सर्वं खल्विदं ब्रह्मासि, त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं मावक्तारं अवश्रोतारं अवधातारं अवधातारं अवाञ्चानुभवशिष्यं अवपश्चात्तात् अवं पुरस्तात् अवोत्तरात् अवदक्षिणात् अवचोद्वार्तात् अवोधरात्तात् सर्वतोमां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्द द्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विद्यानमयोऽसि सर्वं जगदिदं तत्तु जायते सर्वं जगदिदं तत्तस्तिर्षदि सर्वं जगदिदं त्वयिनयमेष्यदि सर्वं जगदिदं त्वयि प्रत्येदि त्वं भूमिरापो नलो नीलो नभ त्वं चक्वालिदापदारि त्वं गुणत्रयातीतः त्वं कालत्रयातीतः त्वं अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं मूलाधारस्थितोऽसि दित्तं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यानं नित्यं त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मा भूर्भुवस्वरो गणादीं पूर्वमुच्चायं वर्णादीं तदनन्तरः अनुस्वारः परतरः अर्धेन्दुरसितं तारेण रुद्रम् एतत्तवमनुस्वरूपं दकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्तयरूपम् बिन्दु उत्तररूपं नादसन्धानं सन्धितासन्धिः शैषा गणेश विद्या गणनायक ऋषिं निश्रद्गायत्री छन्दः गणपतिदेवता ॐ गङ्गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमं कुशधारिणं व्रदं च वरदं हस्तै बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैसुभूषितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृते यपुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनावरं नमो व्रातपतये नमो
पतये नमः प्रमद पतये नमस्ते स्तु लंबोदराय ऐकदंताय विघ्ननाशिने शिवसुताय वरदमूर्तये नमः। ॐ सहनाभवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः।